यथा वै हविषो गृहीतस्य स्कन्दति यथा वै हविषो गृहीतस्य स्कन्दति यथा वै हविषो गृहीतस्य स्कन्दति एवं वाजेदश्वस्य स्कन्दति एवं वा एतदश्वस्य स्कन्दति एवं वा एतदश्वस्य स्कन्दति यत्प्रोक्षितमनालब्धमुत्सृजन्ति प्रोक्षिते मनालब्धमुत्सृजन्ति यत्प्रोक्षितमनालब्धमुत्सृजन्ति यत्प्रोक्षितमनालब्धमुत्सृजन्ति यदस्वचरितानि जुहोति स्तूक्य अन्वाह पोटिकिल्ल அது வேற யதாவி सर्वभूतमेवैनं करोति स्कन्दाय अस्कन्नगुं हित यत्प्रोक्षितमनालब्धमृत्सृजन्ति यत्प्रोक्षितमनालब्धमृत्सृजन्ति यदस्वचरितानि जुहोति यदश्वचरितानि जुहोति यदश्वचरितानि जुहोति सर्वहुतमेवैनं करोत्यस्कन्दाय सर्वहुतमेवैनं करोत्यस्कन्दाय सर्वहुतमेवैनं करोत्यस्कन्दाय अस्कन्नगुं हि तत् अस्कन्नगुं हि तत् अस्कन्नगुं हि तत् यद्धुतस्य स्कन्दति यद्धुतस्य स्कन्दति यद्धुतस्य स्कन्दति ईङ्काराय स्वाहेङ्कृताय स्वाहेत्याह ईङ्काराय स्वाहेङ्कृताय स्वाहेत्याह ईङ्काराय स्वाहेङ्कृताय स्वाहेत्याह एतानि वा अश्वचरितानि एतानि वा अश्वचरितानि एतानि वा अश्वचरितानि चरितैरेवैनगुं समर्थयति चरितैरेवैनगुं समर्दयति चरितैरेवैनगुं समर्दयति तदाहुः अनाहुतयो वा अश्वचरितानि अनाहुतयो वा अश्वचरितानि अनाहुतयो वा अश्वचरितानि नैताहोतव्या इति नैताहोतव्या इति अथो कल्वाहुः होतव्या एव अत्र वा वैवं विश्वानाश्वमेधगं सग्स्थापयति अत्र वा वैवं विद्वानश्वमेधगुं सग्स्थापयति अत्र वा वैवं विद्वानश्वमेधगुं सग्स्थापयति यदश्वचरितानि जुहोति तस्माद्धोतव्या इति बहिर्धावायेनं एतदायतनात् ददाति बहिर्धावायेनमेतदायतनात् ददाति बहिर्धावायेनमेतदायतना ददाति बहिर्धावायेनमेतदायतना ददाति ददाति ரெண்டு தா இருக்கு यदनाद ददाति ओके ரெண்டு தா சொல்றீல்ல ஓகே बहिर्धावायेनमेतदायतनाद तनाद ददाति बहिर्धावायेनमेतदायतनाद ददाति यदनाद ददाति
यदन्नाद्ददाति भ्रातृव्यमस्मै जनयति भ्रातृव्यमस्मै जनयति भ्रातृव्यमस्मै जनयति यस्यानायतनेऽन्यत्राग्नेराहुतिर्जुहोति राहुतिर्जुहोति यस्यानायतनेऽन्यत्राग्नेराहुतिर्जुहोति सावित्र्या इष्ट्याः पुरस्तात् स्विष्टकृतः सावित्र्या इष्ट्या पुरस्तात् स्विष्टकृतः सावित्र्या इष्ट्या पुरस्तात् स्विष्टकृतः आहवनीयेष्वचरितानि जुहोति आहवनीयेष्वचरितानि जुहोति आहवनीयेष्वचरितानि जुहोति आयतन एवास्याहुतिर्जुहोति आयतन एवास्याहुतिर्जुहोति आयतन एवास्याहुतिर्जुहोति नास्मै भ्रातृव्यं जनयति नास्मै भ्रातृव्यं जनयति नास्मै भ्रातृव्यं जनयति तदाहुः यज्ञमुखे यज्ञमुखे होतव्याः यज्ञमुखे होतव्याः यज्ञमुखे होतव्याः यज्ञस्य क्लिप्त्यै सुवर्गस्य लोकस्यानुख्यात्याजिति सुवर्गस्य लोकस्यानुख्यात्यायिति सुवर्गस्य लोकस्यानुख्यात्यायिति अथो खल्वाहुः यज्ञमुखे जुहुजात् यज्ञमुखे जुहुयात् यज्ञमुखे जुहुयात् पशुभिर्यजमानं व्यर्दयेत् पशुभिर्यजमानं व्यर्दयेत् अपसुवर्गान् लोकात् पद्येत अवसुवर्गाल्लोकात् पद्येत पापीयान् स्यादिति सकृदेव होतव्याः सकृदेव होतव्याः न यजमानं पशुभिर्व्यर्दयति अभिसुवर्गं लोकं जयति अभिसुवर्गं लोकं जयति न पापीयान् भवति अष्टाचत्वारिंशदमश्वरूपाणि जुहोति अष्टाचत्वारिंशतमश्वरूपाणि जुहोति अष्टाचत्वारिगं ददक्षरा जगति अष्टाचत्वारिगं दक्षरा जगति अष्टाचत्वारिगं द्वादक्षरा शतक्षरा अष्टाचत्वारिंशदक्षरा जगति अष्टाचत्वारिंशदक्षरा जगति जागतो स्वप्राजापत्यः समृद्ध्यै जागतोष्वप्राजापत्यः समृद्ध्यै एकमतिरिक्तं जुहोति तस्मादेक प्रजा स्वर्धुकः तस्मादेक प्रजा स्वर्धुकः विभोर्मात्रा प्रभो पित्रेत्याह
विभुर्मात्रा प्रभु पित्रेत्याह विभुर्मात्रा प्रभु पित्रेत्याह इयं वै माता इयं वै माता इयं वै माता असौ पिता असौ पिता असौ पिता आभ्यामेवैनं परिददाति आभ्यामेवैनं परिददाति आभ्यामेवैनं परिददाति अश्वोऽसि हयोऽसीत्याह अश्वोऽसि हयोत्सीत्याह अश्वोऽसि हयोसीत्याह शास्त्रेवैनमेतत् शास्येवैनमे शास्त्येवैन शास्त्येवैनमेतत् शास्त्येवैनमेतत् तस्माच्छिष्टा प्रजा जायन्ते तस्माच्छिष्टा प्रजा जायन्ते तस्माच्छिष्टा प्रजा जायन्ते अत्योऽसीत्याह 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 तस्मादश्वः सर्वान् पशूनत्येति तस्मादश्वः सर्वान् पशून्नत्येति तस्मादश्वः सर्वान् पशून्नत्येति तस्मादश्वः सर्वेषां पशूनागश्रैष्ठ्यं गच्छति तस्मादश्वः सर्वेषां पशूनागश्रेष्ठ्यं श्रेष्ठ्यं गच्छति तस्मादश्वः तस्मादश्वः सर्वेषां पशूनागश्रेष्ठ्यं गच्छति प्रयसश्रैष्ठ्यमाप्नोति प्रयशश्रेष्ठ्यमाप्नोति प्रयशश्रेष्ठ्यमाप्नोति एवं वेद य एवं वेद य एवं वेद नरोऽस्यर्वासि सप्तिरसि वाज्यसीत्याह नरोऽस्यर्वासि सप्तिरसि वाज्यसीत्याह सर्वासि नरोस्सर्वासि सर्वासि नरोस्यर्वासि सप्तिरसि वाज्यसीत्याह रूपमेवास्यैतन्महिमानं व्याचष्टे रूपमेवास्यैतन्महिमानं व्याचष्टे रूपमेवास्यैतन्महिमानं व्याचष्टे यजुर्नामासीत्याह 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 एतद्वा अस्य प्रियन्नामधेयम् एतद्वा अश्वस्य प्रियं नाम एतद्वा अश्वस्य एतद्वा अश्वस्य प्रियं नाम मदेयम् एतद्वा अश्वस्य प्रियं नाम मदेयम् प्रियेणैवैनं नामधेयेनाभिवदति प्रियेणैवैनं नामधेये नाभिवदति प्रियेणैवैनं नामधेये नाभिवदति तस्मादप्यामित्रौ सङ्गत्य नाम्ना चेद्ध्वजेते मित्रमेव भवतः आदित्यानां पत्वान् विहीत्याह आदित्यानैवैनं गमयति अग्नजे स्वाहा स्वाहेन्द्राग्निभ्यामिति पूर्वहोम जुहोति अग्नये स्वाहा स्वाहेन्द्राग्निभ्यामिति पूर्वहोमान् जुहोति अग्नये स्वाहा स्वाहेन्द्राग्निभ्यामिति पूर्वहोमान् जुहोति पूर्वजेव द्विषन्तं भ्रातृव्यमतिक्रामति पूर्व एव द्विषन्तं भ्रातृव्यमतिक्रामति पूर्व एव द्विषन्तं भ्रातृव्यमतिक्रामति भूरसि भुवे त्वा भव्याय त्वा भविष्यते भूरसि भुवे त्वा भव्याय त्वा भूरसि भुवे त्वा भव्याय त्वा भूरसि भुवे त्वा भव्याय त्वा भविष्यते
त्वेत्सृजति सर्वत्वाय भविष्यते त्वेत्सृजति भविष्यते त्वेत्सृजति भविष्यते सृजति सृजति सर्वत्वाय भविष्यते सृजति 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 त्वेत्सृजति सृजति सर्वत्वाय भविष्यते सृजति भविष्यते त्वेत्सुत्सृजति भविष्यते त्वेत्युत्सृजति भविष्यते त्वेत्युत्सृजति सर्वत्वाय भविष्यते त्वेत्युत्सृजति सर्वत्वाय देवा आशापा बोरसि भुवे त्वा भव्याय त्वा भविष्यते त्वेत्युत्सृजति सर्वत्वाय बोरसि भुवे त्वा भव्याय त्वा भविष्यते त्वेत्युत्सृजति सर्वत्वाय बोरसि भुवे त्वा भव्याय त्वा भविष्यते त्वेत्युत्सृजति सर्वत्वाय देवा आशापाला जेतं देवेभ्यो स्वं मेधाय प्रोक्षितं गोपायतेत्याह देवा आशापालायेतं देवेभ्यो स्वं मेधाय प्रोक्षितं गोपायतेत्याह देवा आशापालायेतं देवेभ्यो स्वं मेधाय प्रोक्षितं गोपायतेत्याह शतं वैतल्प्या राजपुत्रा देवा आशापालाः शतं वैतल्प्या राजपुत्रा देवा आशापालाः शतं वैतल्प्या राजपुत्रा देवा आशापालाः तेभ्य वैनं परिददाति तेभ्य एवैनं परिददाति तेभ्य एवैनं परिददाति ईश्वरो वा अश्वप्रमुक्तः पराम्परावदङ्गन्तोः ईश्वरो वा अश्वप्रमुक्तपरां परात्वतं गन्तोः ईश्वरो वा अश्वप्रमुक्तपरां परावतं गन्तोः इह धृते स्वाहेह विधृते स्वाहेह रन्ते स्वाहेह रमते स्वाहेति चतुर्ष पत्सु जुहोति इह घृते स्वाहेह विधृते स्वाहेह रन्ते स्वाहेह रमते स्वाहेति चतुर्षु पत्सु जुहोति इह घृते स्वाहेह विधृते स्वाहेह रन्ते स्वाहेह रमते स्वाहेति चतुर्षु पत्सु पत्सु जुहोति इह घृते स्वाहेह विधृते स्वाहेह रन्ते स्वाहेह रमते स्वाहेति चतुर्षु पत्सु जुहोति एतावा अश्वस्य बन्धनम् एतावा अश्वस्य बन्धनम् एतावा अश्वस्य बन्धनम् ताभिरेवैनं बध्नाति ताभिरेवैनं बध्नाति ताभिरेवैनं बध्नाति तस्मादश्वप्रमुक्तो बन्धनमागच्छति तस्मादश्वप्रमुक्तो बन्धनमागच्छति तस्मादश्वप्रमुक्तो बन्धनमागच्छति तस्मादश्वप्रमुक्तो बन्धनं न जहाति तस्मादश्वप्रमुक्तो बन्धनं न जहाति तस्मादश्वप्रमुक्तो बन्धनं न जहाति राष्ट्रं वा अश्वमेधः राष्ट्रं वा अश्वमेधः मेधः राष्ट्रं वा अश्वमेधः राष्ट्रे खलु वाजेते व्याजच्छन्ते राष्ट्रे खलु वा एते व्यायच्छन्ते राष्ट्रे खलु वा एते व्यायच्छन्ते ये स्वं मेध्यगुं रक्षन्ति ये स्वं मेध्यगुं रक्षन्ति ये स्वं मेध्यगुं रक्षन्ति तेषां य उदृचन्न गच्छन्ति तेषां य उदृचं गच्छन्ति तेषां य बुदृचं गच्छन्ति तेषां य बुदृचं गच्छन्ति राष्ट्रादेवते राष्ट्रं गच्छन्ति राष्ट्रादेवते राष्ट्रं गच्छन्ति राष्ट्रादेवते राष्ट्रं गच्छन्ति अथ य उदृचन्न गच्छन्ति अथ य उदृचन्न गच्छन्ति अथ य उदृचन्न
व्यवच्छन्ति राष्ट्रादेवते व्यवच्छिद्यन्ते राष्ट्रादेवते छिद्यन्ते छिद्यन्ते राष्ट्रादेवते व्यवच्छिद्यन्ते परावायेष सिच्यते परावा एष सिच्यते परावा एष सिच्यते यो बलोऽश्वमेधेन यजते यो बलोऽश्वमेधेन यजते यो बलोऽश्वमेधेन यजते यदमित्रा अश्वं विन्देरन्ने यदमित्रा अश्वं विन्देरन् यदमित्रा अश्वं विन्देरन् अन्येता अस्य यज्ञः अन्येता अस्य यज्ञः अन्येता अस्य यज्ञः चतुश्शता रक्षन्ति चतुश्शता रक्षन्ति यज्ञस्याघाताय यज्ञस्याधाताय ओके यज्ञस्याघाताय अथान्यमानीय प्रोक्षेयोः अथान्यमानीय प्रोक्षेयुः सैव ततः प्रायश्चित्तिः सैव ततः प्रायश्चित्तिः प्रजापतिर्कामयताश्वमेधेन यजेयेति प्रजापतिर्काम यताश्वमेधेन यजेयेति प्रजापतिर्कामयताश्वमेधेन यजेयेति सतपोतप्यत तस्य ते पानस्य सप्तात्मनो देवता उदक्रामन् सा दीक्षा भवत् सा दीक्षा भवत् स एतानि वैश्वदेवान्यपश्यत् तान्यजुहोत् तैर्वै स दीक्षामवारुन्ध यद्वै ईश्वदेवानि जुहोति दीक्षामेव तैर्यजमानो वरुन्धे यजमानो वरुन्धे दीक्षामेव तैर्यजमानो वरुन्धे सप्तजुहोति सप्तहिता देवता उदक्रामन् सप्तहिता देवता उदक्रामन् सप्तहिता देवता उदक्रामन् अन्वहं जुहोति अन्वहमेव दीक्षामवरुन्धे त्रीणि वैश्वदेवानि जुहोति चत्वार्योर्ग्रहणानि यौद्ग्रहणानि ओके चत्वार्योद्ग्रहणानि सप्त सम्पद्यन्ते सप्तवैशीर्षण्याः प्राणाः प्राणादीक्षा प्राणैरेव प्राणान् दीक्षामवरुन्धे प्राणैरेव प्राणान् दीक्षामवरुन्धे एकविंशतिर्वैश्वदेवानि जुहोति एकविंशतिं वैश्वदेवानि जुहोति एकविंशतिर्वै देवलोकाः द्वादशमासाः पञ्चर्तवः
द्वादशमासा पञ्चर्तवः द्वादशमासा पञ्चर्तवः त्रय इमे लोकाः त्रय इमे लोकाः त्रय इमे लोकाः असावादित्यजेकविगुंसः असावादित्य एकविगुंसः असावादित्य एकविगुंसः एषु वर्गो लोकः एष सुवर्गो लोकः एष सुवर्गो लोकः तद्दैव्यं क्षत्रम् तद्दैव्यं क्षत्रं तद्दैवं क्षत्रं दैव्यं क्षत्रम् तद्दैव्यं क्षत्रं तद्दैव्यं क्षत्रं सा श्रीः सा श्रीः तद्ब्रध्नस्य विष्टपम् तद्ब्रध्नस्य विष्टपं तद्ब्रध्नस्य विष्टपं तत्स्वराज्यमुच्यते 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 त्रिगुंशतमोद्ग्रहणानि जुहोति त्रिगुंशतमोद्ग्रहणानि जुहोति त्रिगुंशतमोद्ग्रहणानि जुहोति त्रिगुंशदक्षरा विराट् त्रिगुंशदक्षरा विराट् त्रिगुंशदक्षरा त्रिगुंशदक्षरा विराट् त्रिगुंशदक्षरा विराट् अन्नं विराट् अन्नं विराट् अन्नं विराट् विराजैवान्नाद्यमवरुन्धे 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 त्रेधा विभज्य देवतां जुहोति त्रेधा विभज्य देवतां जुहोति त्रेधा विभज्य देवतां जुहोति ह्यावृतो वि देवाः त्र्यावृतो वै देवाः त्र्यावृतो वै देवाः ह्यावृत इमे लोकाः त्र्यावृत इमे लोकाः त्र्यावृत इमे लोकाः येषां लोकानां क्लृप्त्यै येषां लोकानामाप्त्यै येषां पुटक येषां लोकानामाप्त्यै येषां लोकानामाप्त्यै येषां लोकानामाप्त्यै येषां लोकानां क्लृप्त्यै येषां लोकानां क्लिप्त्यै येषां लोकानां क्लिप्त्यै अपवाये तस्मात् प्राणाक्रामन्ति अपवायेतस्मात् एतस्मात् प्राणाक्रामन्ति अपवायेतस्मात् प्राणाक्रामन्ति यो दीक्षामतिरेचयति यो दीक्षामतिरेचयति यो दीक्षामतिरेचयति सप्ताहं प्रचरन्ति सप्ताहं प्रचरन्ति सप्ताहं प्रचरन्ति सप्तवैशीर्षण्या प्राणाः सप्तवैशीर्षण्या प्राणाः सप्तवैशीर्षण्या प्राणाः प्राणादीक्षा प्राणादीक्षा प्राणैरेव प्राणान् दीक्षामवरुन्धे प्राणैरेव प्राणान् दीक्षामवरुन्धे प्राणैरेव प्राणान् दीक्षामवरुन्धे पूर्णाहुतिमुत्तमां जुहोति पूर्णाहुतिमुत्तमां जुहोति पूर्णाहुतिमुत्तमां जुहोति सर्वं वै पूर्णाहुतिः सर्वं वै पूर्णाहुतिः सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति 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 अथो इयं वै पूर्णाहुतिः अतो इयं वै पूर्णाहुतिः अतो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति अस्यामेव प्रतिष्ठति अस्यामेव प्रतिष्ठति प्रजापतिरश्वमेधमसृजत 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 तगं सृष्टन्न किञ्चनोतयच्छत् तगुं सृष्टं न तगुं सृष्टं न किञ्चनोदयच्छत् तगुं सृष्टं न किञ्चनोदयच्छत् तं वै ईश्वदेवान् देवान्ये वोदयच्छन् तं वै ईश्वदेवान्ये वोदयच्छन् तं वै ईश्वदेवान्ये वोदयच्छन्
तं वैश्वदेवान् येवोदयच्छन् यद्वैश्वदेवानि जुहोति यद्वैश्वदेवानि जुहोति यद्वैश्वदेवानि जुहोति यद्वैश्वदेवानि जुहोति यज्ञस्योद्यत्यै स्वाहाधिमाधीताय स्वाहेत्याह स्वाहाधिमाधीताय स्वाहा स्वाहादिमादिताय स्वाहा स्वाहा स्वाहादिमाधीताय स्वाहा स्वाहादिमादिताय स्वाहा स्वाहादिमादिताय स्वाहा स्वाहाधीतं मनसे स्वाहा स्वाहादितं मनसे स्वाहा स्वाहादितं मनसे स्वाहा स्वाहा मन प्रजापतये स्वाहा स्वाहा मन प्रजापतये स्वाहा स्वाहा मन प्रजापतये स्वाहा स्वाहा कस्मै स्वाहा कथमस्मै स्वाहेति प्राजापत्ये मुख्ये भवतः काय स्वाहा कस्मै स्वाहा कथमस्मै स्वाहेति प्राजापत्ये मुख्ये भवतः काय स्वाहा कस्मै स्वाहा कथमस्मै स्वाहेति प्राजापत्ये मुख्ये भवतः प्रजापतिमुखाभिरेवैनं देवताभिरुद्यच्छते प्रजापतिमुखाभिरेवैनं देवताभिरुद्यच्छते प्रजापतिमुखाभिरेवैनं देवताभिरुद्यच्छते स्वाहादित्यै मह्यै स्वाहादित्यै सुमृडीकाय स्वाहेत्याह आदित्यै स्वाहादित्यै मह्यै स्वाहा मह्यै स्वाहादित्यै सुमृडीकायै स्वाहेत्याह आदित्यै स्वाहादित्यै मह्यै स्वाहादित्यै सुमृडीकायै स्वाहेत्याह इयं वा अदितिः इयं वा अदितिः अस्यायैवैनं प्रतिष्ठायोद्यच्छते अस्यायैवैनं प्रतिष्ठायोद्यच्छते अस्यायैवैनं प्रतिष्ठायोद्यच्छते सरस्वत्यै स्वाहा सरस्वत्यै बृहत्यै स्वाहा सरस्वत्यै पावकाय स्वाहेत्याह सरस्वत्यै स्वाहा सरस्वत्यै बृहत्यै स्वाहा सरस्वत्यै पावकायै स्वाहेत्याह सरस्वत्यै स्वाहा सरस्वत्यै बृहत्यै स्वाहा सरस्वत्यै पावकायै स्वाहेत्याह वाग्वै सरस्वती वाग्वै सरस्वती वाग्वै सरस्वती वाचैवैनमुद्यच्छते वाचैवै नमुद्यच्छते वाचैवै नमुद्यच्छते पोष्णे स्वाहा पोष्णे प्रपच्छाय स्वाहा पोष्णे नरन्धिषाय स्वाहेत्याह पूष्णे स्वाहा पूष्णे प्रपत्याय स्वाहा पूष्णे नरन्दिषाय स्वाहेत्याह पूष्णे स्वाहा पूष्णे प्रपत्याय स्वाहा पूष्णे नरन्दिषाय स्वाहेत्याह पशवो वै पूषा पशवो वै पूषा पशवो वै पूषा पशुभिरेवैनमुद्यच्छते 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 त्वष्ट्रे स्वाहा त्वष्ट्रे तुरीपाय स्वाहा त्वष्ट्रे पुरुरूपाय स्वाहेत्याह त्वष्ट्रे स्वाहा त्वष्ट्रे तुरीपाय स्वाहा त्वष्ट्रे पुरुरूपाय स्वाहेत्याह त्वष्ट्रे स्वाहा त्वष्ट्रे
तुरीपाय स्वाहा त्वष्ट्रे पुरुरूपाय स्वाहेत्याह त्वष्टा वै पशूनां मिथुनानागुं रूपकृत् त्वष्टा वै पशूनां मिथुनानागुं रूपकृत् त्वष्टा वै पशूनां मिथुनानागुं रूपकृत् रूपमेव पशुषु ददाति रूपमेव पशुषु ददाति रूपमेव पशुषु ददाति अथो रूपैरेवैनमुद्यच्छते अतो रूपैरेवैनमुद्यच्छते अतो रूपैरेवैनमुद्यच्छते विष्णवे स्वाहा विष्णवे निखुर्यपाय स्वाहा विष्णवे निभूयपाय स्वाहेत्याह विष्णवे स्वाहा विष्णवे निकुर्यपाय स्वाहा विष्णवे निभूयपाय स्वाहेत्याह विष्णवे स्वाहा विष्णवे निकुर्यपाय स्वाहा विष्णवे निभूयपाय स्वाहेत्याह यज्ञो वै विष्णुः यज्ञो वै विष्णुः यज्ञो वै विष्णुः यज्ञायैवैनमुद्यच्छते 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 पूर्णाहुतिमुत्तमां जुहोति पूर्णाहुतिमुत्तमां जुहोति पूर्णाहुतिमुत्तमां जुहोति प्रत्युत्तब्ध्यै स यत्त्वाय प्रत्युत्तब्ध्यै स यत्त्वाय प्रत्युत्तब्ध्यै प्रत्युत्तब्ध्यै झै तब्ध्यै झै ध्यै प्रत्युत्तब्ध्यै सयत्वाय प्रत्युत्तब्ध्यै सयत्वाय सावित्रमष्टाकपालं प्रातर्निर्वपति सावित्रमष्टाकपालं प्रातर्निर्वपति सावित्रमष्टाकपालं प्रातर्निर्वपति अष्टाक्षरा गायत्री अष्टाक्षरा गायत्री अष्टाक्षरा गायत्री गायत्रं प्रातः सवनं गायत्रं प्रातः सवनं गायत्रं प्रातः सवनं प्रातः सवनादेवैनं गायत्रिजा छन्दसोऽधि निर्मिमीते प्रातः सवना देवैनं गायत्र्या छन्दसोऽधि निर्मिमीते प्रातः सवना देवैनं गायत्र्या छन्दसोऽधि निर्मिमीते अथो प्रातः सवनमेव तेन आप्नोति अतो प्रातः सवनमेव तेन आप्नोति अतो प्रातः सवनमेव तेन आप्नोति गायत्रीं छन्दः गायत्रीं छन्दः सवित्रे प्रसवित्रजेकादशकपालं मध्यन्दिने सवित्रे प्रसवित्र एकादशकपालं मध्यन्दिने सवित्रे प्रसवित्र एकादशकपालं मध्यन्दिने एकादशाक्षरा त्रिष्टुभ एकादशाक्षरा त्रिष्टुभ एकादशाक्षरा त्रिष्टुभ त्रैष्टुभं माध्यन्दिनगुं सवनं त्रैष्टुभं माद्यन्दिनगुं सवनं त्रैष्टुभं माद्यन्दिनगुं सवनं माद्यन्दिना देवैनगुं सवना तृष्टुभच्छन्दसोऽधि निर्मिमीते माद्यन्दिना देवैनगुं सवना तृष्टुभच्छन्दसोऽधि निर्मिमीते माद्यन्दिना देवैनगुं सवना तृष्टुभच्छन्दसोऽधिर्निर्मिमीते माद्यन्दिनमेव सवनं तेनाप्नोति अथो माद्यन्दिनमेव सवनं तेनाप्नोति अथो माद्यन्दिनमेव सवनं तेनाप्नोति त्रिष्टुभं छन्दः सवित्र आसवित्रे द्वादशकपालमपराह्णे सवित्र आसवित्रे
सवित्रे द्वादशकपालमपराह्वे अपराह्णे राह्णी अपराह्णीं सवित्र आसवित्रे द्वादशकपालमपराह्णे द्वादशाक्षरा जगति द्वादशाक्षरा जगति द्वादशाक्षरा जगति जागतं तृतीयसवनम् जागतं तृतीयसवनं जागतं तृतीयसवनं तृतीयसवना देवैनं जगत्याच्छन्दसोऽधिनिर्मिमीते तृतीयसवना तृतीयसवना देवैनं जगत्याश्छन्दसोऽधिनिर्मिमीते तृतीयसवना देवैनं छन्दसोऽधिनिर्मिमीते अथो तृतीयसवनमेव तेनाप्नोति अथो तृतीयसवनमेव न तेनाप्नोति अथो तृतीयसवनमेव तेनाप्नोति जगतीं छन्दः जगतीं छन्दः ईश्वरो वा अश्वप्रमुक्तः पराम्परावतं गन्तोः ईश्वरो वा अश्वप्रमुक्तः पराम्परावतं गन्तोः ईश्वरो वा अश्वप्रमुक्तः पराम्परावतं गन्तोः धृति स्वाहेह विधृति स्वाहेह रन्ति स्वाहेह रमति स्वाहेति चतस्र आहुतिर्जुहोति इह धृते स्वाहेह विधृते स्वाहेह रन्ते स्वाहेह रमते स्वाहेते चतस्राहुतिर्जुहोति इह धृते स्वाहेह विधृते स्वाहेह रन्ते स्वाहेह रमते स्वाहेते चतस्राहुतिर्जुहोति चतस्रो दिशः दिग्भिरेवैनं परिगृह्णाति आश्वत्थो व्रजो भवति प्रजापतिर्देवेभ्यो निलायत अश्वरूपं कृत्वा सोऽश्वत्थेदं वत्सरमतिष्ठत् सोऽश्वत्थे संवत्सरमतिष्ठत् तदश्वत्थस्याश्वत्थत्वं यदाश्वत्थो व्रजो भवति यदाश्वत्थो व्रजो भवति स्वयेवैनं यो नो प्रतिष्ठापयति स्वयेवैनं यो नो प्रतिष्ठापयति हरिः ओम्